ओम सहस्राः इदं स्वाहा ओम मातन्नो अग्ने वरुणस्य विद्वान् देवस्य हेदो अवयासि दुष्टाः रजतिष्ठो महिततमः ओसु जानो विश्वाद्वेषा कुंभि प्रमोमुख्य स्वाहा इदम् अग्नि वरुणाभ्याम् ओम सतन्नो अग्ने वमो भवति नेदिशो अभ्या उषतो वयुषो अवयक्षनो वरुणगुंवरानो देहि त्रिगुंवरो नैदित्वाः इदम् अग्नि वरुणाभ्याम् ओम आयासाने असन्निभिसते पार्श्वततमिदं मयाहि अयासोदिकिवहास्यान् देहि भेगजगुंसाः इदम् अग्नै ओम जेते सदं वरुणजेतकन्नक्याः पाशादिगता महान्तः ते भिरणो अतिसवितो तविष्णुर्वे मञ्चतुमर्थसर्काः स्वाहा इदं वरुणाय विद्रे विश्वते विश्वज्योतिर्ज्योतिषकेभ्यः ओम अमृतमं वरुणपासम् अस्मदाधवं विमतगुं सदाय धावनाट्यपतेतमानाय स्वाहा इदं वर्णाय